श्री एकात्मतास्तोत्रम्। ॐ सच्चिदानन्दरूपाय नमस्तु परमात्मने ज्योतिर्मयस्वरूपाय विश्वमङ्गलमूर्तये। प्रकृतिः पञ्चभूतानि ग्रहः लोकसरस्तथा दिशः कालस्य सर्वेषां सदा कुर्वन्तु मङ्गलम्। रत्नाकारधूतपदं हिमालयकिरीटिनीं ब्रह्मराजर्षिरत्नध्यं वन्दे भारतमातरम्। महेन्द्रमलयः शय्यो देवतात्मा हिमालयः ध्येयो रैवतको बिन्धो गिरीश्वरबलिस्तथा। गङ्गा सरस्वती सिन्धु ब्रह्मपुत्रस्य गण्डकी कावेरी यमुना रेवा कृष्णा गोदा महानदी। अयोध्या मथुरा माया काशी काञ्ची अवन्तिका वैशाली द्वारिका धेया पुरी तक्षशिला गया। प्रयागः पाटलिपुत्रं विजयानगरं महत्। इन्द्रप्रस्थः सोमनाथः तथा मृतसरः प्रियम्। चतुर्वेदः पुराणानि सर्वोपनिषदस्तथा रामायणं भारतं स गीता सद्दर्शनानि स। जैनागमस्त्रिपिटका गुरुग्रन्थः शतं गिरः। एषा ज्ञाननिधिः श्रेष्ठः श्रद्धेयो हृदि सर्वदा। अरुन्धत्यानुसूया सा सावित्री जानकी सती। द्रौपदी कन्नगी गार्गी मीरा दुर्गावती तथा। लक्ष्मीरहल्या सन्नम्मा रुद्रमम्बा सुविक्रमा। निवेदिता शारदा सा प्रणम्या मातृदेवतः। श्रीरामो भरतः कृष्णो भीष्मो धर्मस्तथार्जुनः। मार्कण्डेयो हरिश्चन्द्रः प्रह्लादो नारदः ध्रुवः। हनुमान् स जनको व्यासो वसिष्ठः शुको बलिः। दधीचि विश्वकर्माणो पृथु वाल्मीकि भार्गवः। भगीरथस्यैकलव्यो मनुर्धन्वन्तरिस्तथा। श्रीविश्वरन्ति देवस्य पुराणोन्मितकीर्तयः। बुद्धा जिनेन्द्रगोरक्षः पाणिनिश्च पतञ्जलिः। शङ्करो मध्वनिम्बार्को श्रीरामानुजवल्लभो। झूलेलोलथ चैतन्यः तिरुवल्लुवरस्तथा। न्यायन्मारलबारस्य कम्बस्य बसवेश्वरः। देवलो रविदासस्य कबीरो गुरुनानकः। नरसिंहतुलसीदासो दशमे सदृढव्रतः। श्रीमत्शङ्करदेवस्य बन्धुसायनमाधवो। ज्ञानेश्वरस्तुकारामो रामदासः पुरन्दरः। विरसा सहजानन्दो रामानन्दस्तथा महान्। वितरन्तु सदैवैते देवीं सद्गुणसम्पदम्। भरतर्षिः कालिदासः श्रीभोजो जनकस्तथा। शूरदासस्त्यागराजो रसखानस सत्कविः। रविवर्मा भातखण्डे भाग्यचन्द्रस्य भूपतिः। कलावन्तस्य विख्यातः स्मरणीया निरन्तरम्। अगस्त्यः कम्बुकौण्डिन्यो राजेन्द्रशोलवंशजः। अशोकः पुष्यमित्रस्य खाराबेलः सुनीतिमान्। चाणक्यचन्द्रगुप्तौ स विक्रमः शालिवाहनः। समुद्रः गुप्तश्री हर्षः शैलेन्द्रो बम्पराबलः। लासित भास्करवर्मा स यशोधर्मा सहूनजीत्। श्रीकृष्णदेवरायस्य ललितादित्य उज्ज्वलः। मसुनूरिनायकौ तौ। प्रतापः शिवभूपतिः। रणजित्सिंह इत्येते वीरा विख्यातविक्रमः। वैज्ञानिकस्य कपिलः कनादः सुश्रुतस्तथा। शरको भास्कर्याचार्यो वराहमिहिरः सुधिः। नागार्जुनो भरद्वाजः आर्जभट्टो वसुरुधः। ठेयो वेङ्कटरामस्य विज्ञा रामानुजादयः। रामकृष्णो दयानन्दो रवीन्द्रो राममोहनः। रामतीर्थो अरविन्दस्य विवेकानन्द उद्वसः। दादाभाई गोपबन्धु तिलको गान्धिरादृतः। रमणो मालवीयस्य श्रीसुब्रह्मण्यभारती। सुभाषः प्रणवानन्दः कान्तिवीरो विनायकः। ठक्करो भीमरावस्य फुले नारायणो गुरु। संघशक्तिप्रणेतारो केशवो माधवस्तथा। स्मरणीयः सदैवैते नवचैतन्यदायकः। अनुक्ता ये भक्ता प्रभुशरणसंसक्तहृदयः। अनिर्दिष्टवीरा अजिसमरमुद्धस्तरिपवः। समाजो उद्धर्तारः सुहितिकरविज्ञाननिपुणः। नमस्तेभ्यो भूयात् सकलसुजनेभ्यः प्रतिदिनम्। इदम् एकात्मतास्तोत्रम् श्रद्धया यः सदा पठेत्। स राष्ट्रधर्मनिष्ठावान् अखण्डं भारतं स्मरेत्। अखण्डं भारतं स्मरेत्। अखण्डं भारतं स्मरेत्। जियात भारत माता।